हीमकुन्दमृणालाभं दैत्यनं परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। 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 हीमकुन्दमृणालाभं दैत्यनं परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्।
परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनं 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 परमं गुरुं
सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं
सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनं परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनं परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनं परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनं परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनं परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनं परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनं परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनं परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनं परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनं परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनं परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनं परमं गुरुं
सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यानां परमं गुरुं
सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनं परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनं परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनं परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनं परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनं परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनं परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनं परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनं परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनं परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनं परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनं परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनं परमं गुरुं
सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं
सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं
सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। हीमकुन्दमृणालाभं दैत्यनां परमं गुरुं सर्वशस्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्।